श्रीमद्वाल्मीकि रामायणं युद्धकाण्डं चतुर्थः सर्गः। श्रीराम प्रभृतिभिः सह वानरसैन्यस्य प्रस्थानं सागरतटे निवेशश्च। श्रुत्वा हनुमतो वाक्यं यथा वदनुपूर्वशः ततो ब्रवीन्महातेजा रामः सत्यपराक्रमः। यन्निवेदयसे लङ्कां पुरीं भीमस्य रक्षसः क्षिप्रमेनां वधिष्यामि सत्यमेतद्ब्रवीमि ते। अस्मिन् मुहूर्ते सुग्रीव प्रयाणमभिरोचय युक्तो मुहूर्ते विजये प्राप्तो मध्यं दिवाकरः। सीतां हृत्वा तु तद्यातो क्वासौ यास्यति जीवितः। सीता श्रुत्वाभियानं मे आसामेष्यति जीविते। जीवितान्ते मृतं स्पृष्ट्वा पीत्वा मृतमिवातुरः। उत्तरा फाल्गुनी हृद्य स्वस्तु हस्तेन योक्ष्यते। अभिप्रयाम सुग्रीव सर्वानीकसमाभृताः। निमित्तानि च पश्यामि यानि प्रादुर्भवन्ति वै। निहत्य रावणं सीतामानयिष्यामि जानकीम्। उपरिष्टाद्धिनयनं स्फुरमाणमिमं मम। विजयं समनुप्राप्तं संसतीव मनोरथं। ततो वानरराजेन लक्ष्मणेन सुपूजितः। उवाच रामो धर्मात्मा पुनरप्यर्थकोविदः। अग्रे यातु बलस्यास्य नीलो मार्गमवेक्षितुं। वृता शतसहस्रेण वानराणां तरस्विनां। फलमूलवता नीलशीतकाननवारिणा। पथा मधुमता चासो सेनां सेनापते नय। दूषयेयुर्दुरात्माना पथि मूलफलोदकम्। राक्षसाः पथि रक्षेथास्तेभ्यस्त्वं नित्यमुद्यतः। निम्नेषु वनदुर्गेषु वनेषु च वनौकसः। अभिप्लुत्याभिपश्येयुः परेषां निहितं बलं। यत्तु फल्गुबलं किञ्चित् तदत्रैवोपपद्यताम्। एतद्धि घोरं नो विक्रमेण प्रयुज्यताम्। सागरौघनिभं भीममग्रानीकं महाबला। कपिसिंहा प्रकर्षन्तु शतशोऽथ सहस्रशः। गजश्च गिरिशङ्कासो गवयश्च महाबलः। गवाक्षश्चाग्रतो यातु गवां दृप्त इवर्षभः। यातु वानरवाहिन्या वानरा प्लवतां पतिः। पालयन् दक्षिणं पार्श्वं ऋषभो वानरर्षभः। गन्धहस्तीव दुर्धर्षस्तरस्वी गन्धमादनः। यातु वानरवाहिन्या सभ्यं पार्श्वमधिष्ठितः। यास्यामि बलमध्येऽहं बलौघमभिहर्षयन्। अधिरुह्य हनुमन्तमैरावतमिवेश्वरः। अङ्गदेनैष संयातो लक्ष्मणश्चान्तकोपमः। सार्वभौमेन भूतेषु द्रविणाधिपतिर्यथा। जाम्बवाश्च सुषेणश्च वेगदर्शी च वानरः। ऋक्षराजो महाबाहु कुक्षिं रक्षन्तु ते त्रयः। राघवस्य वचा श्रुत्वा सुग्रीवो वाहिनीपतिः। व्याधिदेशमहावीर्यो वानरान् वानरर्षभः। ते वानरगणा सर्वे समुत्पत्य महौजसः। गुहाभ्यः शिखरेभ्यश्च आसु पुप्लुभिरे तदा। ततो वानरराजेन लक्ष्मणेन च पूजितः। जगाम रामो धर्मात्मा ससैन्यो दक्षिणां दिशं। शतैशतसहस्रैश्च कोटिभिश्चायुतैरपि। वारणाभैश्च हरिभिर्ययौ परिभृतस्तदा। तं यान्तमनुयान्ति सा महती हरिवाहिनी। हृष्टा प्रमुदिता सर्वे सुग्रीवेणापि पालिता। आप्लवन्ताप्लवन्तश्च गर्जन्तश्च प्लवङ्गमा।
श्वेलन्तो निनदन्तश्च जग्मुर्वै दक्षिणां दिशं भक्षयन्ता सुगन्धीनि मधूनि च फलानि च उद्वहन्तो महावृक्षान् मञ्जरीपुञ्जधारिणः अन्योन्यं सहसा दृप्ता निर्वहन्ति क्षिपन्ति च पतन्तश्चोत्पतन्त्यन्ये पातयन्त्यपरिपरान् रावणो न निहन्तव्या सर्वे च रजनीचरा इति गर्जन्ति हरयो राघवस्य समीपतः पुरस्तादृषभो नीलो वीराकुमुद एव च पन्थानं शोधयन्ति स्म वानरैर्बहुभिः सह मध्ये तु राजा सुग्रीवो रामो लक्ष्मण एव च बलिभिर्बहुभिर्भीमैर्भृता शत्रुनिबर्हणः हरे शतबलिर्वीरा कोटिभिर्दशभिर्भृतः सर्वामेको ह्यवष्टभ्य ररक्ष हरिवाहिनीं कोटिशतपरिवारा केसरीपनसो गजः अर्कश्च बहुभिः पार्श्वमेकं तस्याभिरक्षति सुषेणो जाम्बवांश्चैव ऋक्षैर्बहुभिरावृतौ सुग्रीवं पुरतः कृत्वा जघनं संरक्षतुः तेषां सेनापतिर्वीरो नीलो वानरपुङ्गवः सम्पतन् प्लवतां श्रेष्ठः तद्बलं पर्यवारयत् दरीमुखा प्रजङ्घश्च जम्भोऽथ रभसा कपिः सर्वतश्च ययुर्वीरास्त्वरयन्त्या प्लवङ्गमान् एवं ते हरिशार्दूला गच्छन्ति बलदर्पिता अपश्यन् गिरिश्रेष्ठं सह्यं गिरिशतायुतं सरांसि च सुफुल्लानि तटाकानि वराणि च रामस्य शासनं ज्ञात्वा भीमकोपस्य भीतवत् वर्जयन्नागराभ्यासास्तथा जनपदानपि सागरौघनिभं भीमं तद्वानरबलं महत् निःससर्पमहाघोरं भीमघोषमिवार्णवम् तस्य दाशरथे पार्श्वे शूरास्ते कपिकुञ्जरा तूर्णमापुप्लुभो सर्वे सदस्वा इव चोदिता कपिभ्यामुह्यमानौ तौ सुशुभा ते नरर्षभौ महद्भ्यामिव संस्पृष्टौ गृहाभ्यां चन्द्रभास्करौ ततो वानरराजेन लक्ष्मणेन सुपूजितः जगाम रामो धर्मात्मा ससैन्यो दक्षिणां दिशं तमङ्गदगतो रामं लक्ष्मणा शुभया गिरा उवाच परिपूर्णार्थं पूर्णार्थप्रतिभानवान् हृतामवाप्य वैदेहीं क्षिप्रं हत्वा च रावणं समृद्धार्थामयोध्यां प्रतियास्यसि महान्ति च निमित्तानि दिवि भूमौ च राघव शुभानि तव पश्यामि सर्वाण्येवार्थसिद्धये अनुवाति शिवो वायुसेनां मृदुहिता सुखा पूर्णवल्गुस्वराश्चेमे प्रवदन्ति मृगद्विजा प्रसन्नाश्च दिशा सर्वा विमलश्च दिवाकरः उशना च प्रसन्नार्चिरनु त्वां भार्गवो गतः ब्रह्मराशिर्विशुद्धश्च शुद्धाश्च परमर्षयः अर्चिस्मन्ताः प्रकाशन्ते ध्रुवं सर्वे प्रदक्षिणं त्रिशङ्कुर्विमलो भाति राजर्षेः पुरोहितः पितामहपुरोऽस्माकम् इक्ष्वाकूणां महात्मनां विमले च प्रकाशे ते विशाखे निरुपद्रवे नक्षत्रं परमस्माकमिक्ष्वाकूणां महात्मनां नैऋतं नैऋतानां च नक्षत्रमतिपीड्यते मूलो मूलवता स्पृष्टो धूप्यते धूमकेतुना सर्वं चैतद्विनाशाय राक्षसानाम् उपस्थितं काले कालगृहीतानां नक्षत्रं ग्रहपीडितं प्रसन्नासुरसाश्चापो वनानि फलवन्ति च प्रवान्ति नाधिका गन्धा
तु कुसुमाद्रुमाः व्यूढानि कपि सैन्यानि प्रकाशन्तेऽधिकं प्रभो देवानामिव सैन्यानि सङ्ग्रामे तारकामये एवमार्य समीक्षैतत्प्रीतो भवितुमर्हसि इति भ्रातरमाश्वास्य हृष्टा सौमित्रिरब्रवीत् अथावृत्य महीं कृष्णां जगाम हरिवाहिनी ऋक्षवानरशार्दूलैर्नखद्रष्टार्युधैरपि कराग्रैश्चरणाग्रैश्च वानरैरुद्धतं रजः भीममन्तर्दधे लोकं निवार्य सवितो प्रभां सपर्वतवनाकाशं दक्षिणां हरिवाहिनी छादयन्ति ययौ भीमाद्यामिवाम्बुदसन्ततिः उत्तरन्त्याश्च सेनाया सततं बहुयोजनं नदीस्रोतांसि सर्वाणि सस्यन्दुर्विपरीतवत् सरांसि विमलाम्भासि द्रुमाकीर्णाश्च पर्वतान् समान भूमिप्रदेशाश्च वनानि फलवन्ति च मध्येन च समन्ताच्च तिर्यक्चादश्च साविशत् समावृत्य महीं कृष्णां जगाम महती चमु तेरिष्टवदना सर्वे जग्मुर्मारुतरङ्घसः हरयो राघवस्यार्थे समारोपितविक्रमा हर्षं वीर्यं बलोद्रेकान् दर्शयन्ता परस्परं विविधाश्चक्रुरध्वनि तत्र केचिद्रुतं जग्मुरुत्पेतुश्च तथा परे केचित् किलकिला चक्रुर्वानरा वनगोचरा प्रास्फोटयश्च पुच्छाने सन्निजघ्नुपदान्यपि भुजान् विक्षिप्य शैलाश्च द्रुमानन्ये बभञ्जिरे आरोहन्तश्च शृङ्गाणि गिरीणां गिरिगोचरा महानादान् प्रमुञ्चन्ति क्षेडामन्ये प्रचक्रिरे ऊरुवेगैश्च ममृदुर्लताजालान्यनेकशः जृम्भमाणाश्च विक्रान्ता विच्चिक्रीडोशिलाद्रुमैः तथा शतसहस्रैश्च कोटिभिश्च सहस्रशः वानराणां सुघोराणां श्रीमत्परिभृता मही सास्मयाति दिवारात्रं महती हरिवाहिनी प्रहष्टमुदिता सर्वे सुग्रीवेणाभिपालिता वानरास्त्वरिता यान्ते सर्वे युद्धाभिनन्दिनः प्रमोक्षयिषवा सीतां मुहूर्तं कापि नावसन् तथा पादपसंवादं नानावनसमायुतं सह्यपर्वतमासाद्य वानरास्ते समारुहन् काननानि विचित्राणि नदीप्रस्रवणानि च पश्यन्नपि ययौ रामा सहैष्य मलयस्य च चम्पकास्तिलकाश्च्यूतान्नशोकान् सिन्धुवारकान् तिनिशान् करवीराश्च भञ्जन्ति स्म प्लवङ्गमा अङ्कोलाश्च करञ्जाश्च प्लक्षण्यग्रोधपादपान् जम्बूकामलकान् नीपान् भुञ्जन्ति स्म प्लवङ्गमा प्रस्तरेषु च रम्येषु विविधा काननद्रुमाः वायुवेगप्रचलिता पुष्पैरवकिरन्ति तान् मारुता सुखसंस्पर्शो वाति चन्दनशीतलः षट्पदैरनुकूजद्भिर्वनेषु मधुगन्धिषु अधिकं शैलराजस्तु धातुभिस्तु विभूषितः धातुभ्यः प्रसृतो रेणुर्वायुवेगेन घट्टितः सुमहद्वानरानीकं छादयामास सर्वतः गिरिप्रस्थेषु रम्येषु सर्वथा सम्प्रपुष्पिताः केतक्या सिन्धुवाराश्च वासन्त्यश्च मनोरमाः माधव्यो गन्धपूर्णाश्च कुन्दगुल्माश्च पुष्पिताः चिरिबिल्वा मधुकाश्च वञ्जुला वकुलास्तथा रञ्जकास्तिलकाश्चैव नागवृक्षाश्च पूजिता चूता पाटलिकाश्चैव कोविदाराश्च पुष्पिता
मुचुलिन्दार्जुनाश्चैव सिंसपाकुटजास्तथा हिन्तालास्तिनिशाश्चैव चूर्णिकानीपकास्तथा नीलाशोकाश्च सरला अङ्कोला पद्मकास्तथा प्रीयमाणैप्लवङ्गैस्तो सर्वे पर्याकुलीकृता वाप्यस्तस्मिन् गिरौ रम्या पल्वलानि तथैव च चक्रवाकानुचरिता कारण्डवनिषेविता प्लवैक्रौञ्चैश्च सङ्कीर्णा वराहमृगसेविता ऋक्षैस्तरक्षुभिः सिंहैः शार्दूलैश्च भयावहै व्यालैश्च बहुभिर्भीमैः सेव्यमाना समन्ततः पद्मैः सौगन्धिकैः फुल्लैः कुमुदैश्चोत्पलैस्तथा वारिजैर्विविधैः पुष्पैः रम्यास्तत्र जलाशया तस्य सानुषु कूजन्ति नानाद्विजगणास्तथा स्नात्वा पीतोदकान्यत्र जले क्रीडन्ति वानराः अन्योन्यं प्लावयन्ति स्म शैलमारुह्य वानराः फलान्यमृतगन्धीनि मूलानि कुसुमानि च बभञ्जुर्वानरास्तत्र पादपानां मदोत्कटा द्रोणमात्रप्रमाणानि लम्बमानानि वानरा ययौ पिबन्ता स्वस्थास्ते मधूनि मधुपिङ्गला पादपानवभञ्जन्तो विकर्षन्तस्तथा लता विदमन्तो गिरिवरान् प्रेयुप्लवगर्षभा वृक्षेभ्योऽन्ये कपयो नदन्तो मधुदर्पिता अन्ये वृक्षान् प्रपद्यन्ते प्रपिबन्त्यपि चापरे बभूव वसुधातैस्तो सम्पूर्णा हरिपुङ्गवै यथा कमलकेदारै पक्वैरिव वसुन्धरा महेन्द्रमथ सम्प्राप्य रामो राजीवलोचनः आरुरोह महाबाहो शिखरं द्रुमभूषितम् तथा शिखरमारुह्य रामो दशरथात्मजः कूर्ममीनसमाकीर्णमपश्यत् सलिलाशयं तेषय्यं समतिक्रम्य मलयं च महागिरिम् आसेदुरानुपूर्वेण समुद्रं भीमनिःशनम् अवरुह्य जगामासु वेलावनमनुत्तमं रामो रमयतां श्रेष्ठा ससुग्रीवा सलक्ष्मणः अथ धौतोपलतलां तोयौघैः सहसोत्थितैः बेलामासाद्य विपुलां रामो वचनमब्रवीत् एते वयमनुप्राप्ता सुग्रीव वरुणालयम् इहेदानीं विचिन्ता सा याना पूर्वमुपस्थिता अतः परमतीरोऽयं सागरा सरितां पतिः न चायमनुपायेन शक्यस्तरितुमर्णवः तदिहैव निवेशोऽस्तु मन्त्रा प्रस्तूयतामिह यथेदं वानरबलं परं पारमवाप्नुयात् इतीव स महाबाहो सीताहरणकर्षितः रामासागरमासाद्य वासमाज्ञापयत्तदा सर्वा सेना निवेश्यन्तां बेलायां हरिपुङ्गव सम्प्राप्तो मन्त्रकालो न सागरस्येह लङ्घने स्वां स्वां सेनां समुत्सृज्य मां च कश्चित् कुतो व्रजेत् गच्छन्तु वानरासूरा गेयं छन्नं भयं च नः रामस्य वचनं श्रुत्वा सुग्रीवः सह लक्ष्मणः सेनां निवेशयत्तीरे सागरस्य द्रुमायुते विरराज समीपस्थं सागरस्य च तद्बलं मधुपाण्डुजला श्रीमान् द्वितीय इव सागरः वेलावनमुपागम्य ततस्ते हरिपुङ्गवा निविष्टाश्च परम्पारं काङ्क्षमाणा महोदधे तेषां निविशमानानां सैन्यसन्नाहनेष्वनः अन्तर्धाय महानादमर्णवस्य प्रशुश्रुवे सा वानराणां ध्वजिनी सुग्रीवेणाभिपालिता त्रिधा निविष्टा महती रामस्यार्थपराभवत् सा महार्णवमासाद्य हृष्टा वानरवाहिनी वायुवेगसमाधूतं पश्यमाना महार्णवं दूरपार
मसंबाधं रक्षोगणनिषेवितं पश्यन्तो वरुणावासं निषेदुर्हरियूथपा चण्डनक्रग्राहघोरं छपादौ दिवसक्षये हसन्तमिव फेनौघैर्नृत्यन्तमिव चोर्मिभिः चन्द्रोदये समुद्भूतं प्रतिचन्द्रसमाकुलं चण्डानिलमहाग्राहैकीर्णं तिमिङ्गिलैः दीप्तभोगैरिवाकीर्णं भुजङ्गैर्वरुणालयम् अवगाढं महासत्त्वैर्नानाशैलसमाकुलं सुदुर्गं दुर्गमार्गं तं गाधमसुरालयं मकरैर्नागभोगैश्च विगाढा वातलोलिता उत्पेतुश्च निपेतुश्च प्रहृष्टा जलराशया अग्निचूर्णमिवाविद्धं भास्वराम्बुमहुरगम् सुरारिनिलयं घोरं पातालविषयं सदा सागरं चाम्बरप्रख्यमम्बरं सागरोपमं सागरं चाम्बरं चेति निर्विशेषमदृश्यत सम्पृक्तं नवसाप्यम्ब सम्पृक्तं च नभोऽम्भसा ऋग्ररूपे स्म दृश्येते तारारत्नसमाकुले समुत्पतितमेघस्य बीचिमालाकुलस्य च विशेषो न द्वयोरासीत् सागरस्याम्बरस्य च अन्योन्यैरहतासक्ता सस्वनुर्भीमनीष्वना ऊर्मया सिन्धुराजस्य महाभीर्य इवाम्बरे रत्नौघजलसन्नादं विषक्तमिव वायुना उत्पतन्तमिव क्रुद्धं यादोगणसमाकुलं ददृशुस्ते महात्मानो वाताहतजलाशयम् अनिलोद्धूतमाकाशे प्रबलान्तमिवोर्मिभिः ततो विस्मयमापन्ना हरयो ददृशुः स्थिता भ्रान्तोर्मिजालसन्नादं प्रलोलमिव सागरम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 4था सर्गः।